देवान आयुः प्रतिरन्तो जीवसे तान् पूर्वयानि विदाहो महे वयं भगं मित्रमादितिं रक्षमश्रीधम्म आर्यमणं वरुणगुं सोममश्विना सरस्वतीनः शुभगामयस्करत तन्नो वातो मयो भुवातु भेकजं तन्माता पृथ्वी तत्पिता द्योः तद्ग्रावाणः सोमसुतो मयो भुवस्तदस्मिना शृणुतं दृष्ण्यायुगम् तमीशानं जगतस्तस्तु खस्पतिन्द्रियञ्जिन्ववसे होमहे वयं पूखानो यथा वेदसामसद्वृधे रक्षिता पायुर्दपदः स्वस्तये स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वा मरुतः।